सस्पिञ्जरा नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा सस्पिञ्जरा नीलग्रीवा विलोहिता नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा नीलग्रीवा विलोहिता नीलग्रीवा इति नीलग्रीवाः विलोहिता इति विलोहिताः भूतानां ये भूतानामधिपतयो भूतानां ये भूतानामधिपतयः भूतानामधिपतयो भूतानामधिपतयो विशिखासोऽधिपतयो भूतानामधिपतयो विशिखासः अधिपतयो विशिखासोऽधिपतयो विशिखादक्कवर्तिनो विशिखासोऽधिपतयो विशिखादक्कवर्तिनः अधिपतयेत्यधिपतयः विशिखादक्कवर्तिनो विशिखासो विशिखासक्कवर्तिनः विशिखासः वर्तिन इति कवर्तिनः ये अन्नेषु ये अन्नेषु विविध्यन्ति विविध्यन्त्यन्नेषु ये अन्नेषु विविध्यन्ति विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु विविध्यन्ति पात्रेषु पिबतः पात्रेषु विविध्यन्ति पात्रेषु पिबतः विविध्यन्ति